नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अदोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीवेंकटेशो वासुदेव प्रद्युम्नामित विक्रमः संकर्षणानिरुद्धश्च शेषाद्रिपतिरेव जनार्दन पद्मनाभकटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधर पुण्डरीकाक्षो सर्वदेवस्तुतो हरिः श्रीनरसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता भूधर पुरुषोत्तमः चोलपुत्र प्रिय शांतो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भोवन्तैकमोजगः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानंद गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोर्वदितेजुतः त्रिकाले पटे नित्यं पापं तस्य न विद्यते राजद्वारे पटे अद्घोरे संग्रामे ऋभुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत्प्राप्नोत् संशयः ऐश्वर्यं राजसनवानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकशोभानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदनॄणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारसंवादे वेङ्कटगिरिमहात्म्ये श्रीलक्ष्मी वेङ्कटेशाय नमः नानाविधपरिमलपत्रपुष्पाक्षतनामावलिपूजां समर्पयामि हरिणीं सुवर्णरतदश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह जातवेदो लक्ष्मीं मनमगामिनीं यस्यां हिरण्यं विन्देयङ्गामः संवरुजानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वह्वये श्रीरमा देवी जुजदा सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिह वह्वये श्रियं चन्द्रां प्रभासां यतता ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां ताम्रणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोद बिल्वः तस्य बलानि तपसानदन्तमायान्तरायाश्च बाह्या अलक्ष्मी उपहितमां देवतगः कीर्तिश्च मणिना सह प्रादुर्भूतास्मि रास्मेऽस्मिन् कीर्तिमद्दिं ददातु मे क्षिप्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमजमद्दिं च सर्वान्निन्नुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीषिणी ईश्वरे गुं सर्वभूतानां त्वामिहो वक्वये श्रियं गोदिं वाचः सत्यमशीमहि वशोनागं रूपमन्यः समयि श्रीशयदां यदः कर्दमेन प्रजाभूतामहि सम्भवकर्दमा श्रियं भाजय मे कुले मातरं पद्ममालिनी आपर्षन्तु सिग्धानि जिक्लेतव समे गृहे निज देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमनपगामिनीं हिरण्यं यस्यां हिरण्यं प्रभूतं गावो दास्याश्वानि विन्ध्येयं पुरुजानः यश्च चिप्रगतो भूत्वा जुहुजा दाज्यमन्वहं पञ्चदशसञ्जात्रिकामः सततं जपेद अश्वधायी जगोदायि धनधायि महाधने धनं मे जुजदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्तिष्वाधिकवेरदं
प्रजानां भवसि माता आयुष्मन्तं करोतु न मां क्रोध न जमात्सर्यन्न लभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा वर्षन्तु देवि भावरिदिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजनवब्रह्मदिशो जैः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मधलायताक्षी विष्णुप्रिये विष्णुमनोनुकूले तत्पादपत्वं महिसन्निधस्वा या सा पद्मासनस्था विपुलकटितटी पद्मभद्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिदा शुभ्रभस्तोत्तरीया लक्ष्मीर्वेङ्गजेन्द्रैर्मणगणयुतैः स्नापिता हेमकुम्भैः नित्यं तावत्महस्ता मम सुहे सर्वमाङ्गल्ययुक्ता शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ पाशमभीतिमुद्रां करेर्वहन्तीं कमलासनस्ताम् बालार्कगौरिप्रतिभां त्रिनेत्रां भजेऽहम्बां जगदीश्वरेन्दा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् भवे भवेनाथ भवे भवस्वमान् बहोद्भवाय नमः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे अस्तु तदा शिवो वनस्पृतोपेतो गण्डाढ्यो गन्धवत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रदुरक्षता धूपमाघ्रापयामि साक्षितप्रत्यं दर्शयामि धूपदीपान्तान् दर्पयामि नैवेद्यान् निवेदयामि या फलनीर्या आफला आपुष्पायाश्च पुष्पिणीः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स भूमिं विश्वदा भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष हेवेदकं सर्वम् यद्भूतं यच्च भव्यं वृदामृतत्वस्य जानः यजन्नेरातिरोहति एतावानश्च महिमा ततोऽज्यायांश्च पूरुषः पादश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोत्तपदै पुरुषः पादस्येह भवात् पुनः ततो विश्वं जक्रामत शासनानशने अभि विराजो अधिपूरुषः पश्चात् भूमिमतो पुनः देवायज्ञमदन्वता ग्रीष्मयुग्मः शरद्दविः त्रिसप्तसमितकृताः अभवन् पुरुषं भजो पुरुषं जातमग्रतः साध्यानुजयश्च सर्वहुतः अमृतं वृषदाज्यं पशोगस्तागोच्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये संहृतं वृषदाज्यं पशोगस्थागुच्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञ सर्वहुतः उजस्सामानिरग्निरे छन्दागोऽसि जग्निरे तस्मादश्व अजायन्त
गावो जग्दिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः तदिदाव्यकल्पयन् मुखं किमस्य कौ बाहु बाहोरपादावुश्चैदे ब्राह्मणस्य मुखमासीत् बाहोराजन्यकृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागो शूद्र शूद्र अजायत चन्द्रमा मनसो जातः चक्षो सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् भाजुरजायत नाभ्या आसीदन्तरिक्षं कृष्णोऽध्यो समवर्धत पद्भ्याम्बोमिर्धिश्रोत्रात् तथा लोकागो अकल्पयन् वेदाहमेदं वरजं महान्तो आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदन् यथास्ते दादा पुरस्ताज्यमुदा जहारा विद्वान् प्रतिदश्रदस्रः तमेवं विद्वान् अमृतः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योन्यो मरीचीनां पदमिष्यन्ति वेदजः यो देवेभ्य आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमरुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् स देवा असन्वदे निश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे भास्वे नक्षत्राणि रूपौ अश्विनो वासो इष्टं मनिषाणाम् ॐ मनिषाणा सर्वं मनिषाणाम् ॐ दशय्यारावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिघातु भेषजौ चन्नास्तद्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः हरिः ॐ सुन्ध्वा सिञ्झा मयजुषा हितप्रदाय नमः श्रद्धायै नमः विभूत्यै नमः सुरभ्यै नमः परमात्मिकायै नमः वाचे नमः पद्मालया नमः पद्मा नमः जय नमः स्वाहा नमः सदा नमः सुधा नमः धन्या नमः हिरण्मया नमः लक्ष्मे नमः नित्यपुष्टा नमः वां विभावर्ते नमः दित्ये नमः दीप्ते नमः दीप्ता नमः उदा नमः उदारण्ये नमः कमला नमः कान्ता नमः कामाक्षे नमः क्रोधदम्बा नमः अनुग्रहपदा नमः वां दीप्ताय नमः लोकजोग विनाशिन्ये नमः वरुणा नमः लोककल्याण निधये निधयेऽग्निनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करणीतटे रमजा रममाणाय वेङ्कटेशाय मङ्गलम् जातरवरे मदाचार्य पुरोगमे राजाये शत्रुदायास्तु मङ्गलो नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यो कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूते जुहायां विश्वमूर्तिज सम्यग्नस्त्वं वषट्कारस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः सन्तदाभोज्योतिरसोमृतं ब्रह्मभोर्भवस्सु वरम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् तानि धानि प्रदर्शन्ते प्रदक्षिणं पदे पदे पावाहं पापकर्माः पापात्मा पापसम्भवः स्वामी हाव्रेया देवाचरणागतवत्सला अन्यदाचरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष नारायण रक्ष रक्ष परमेश्वर आद नमस्कारान् समर्पयामि सर्व अपराध नमस्कारान् समर्पयामि
అయిపోయింది.